विश्वम् विष्णुर्वशत्कारो भूतभव्यभवत्प्रभुः भूतहृग्भूतवृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानाम् परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदाम् नेता प्रधानपुरुषेश्वरः नारसिंभव पुष्मान् केशवः पुरुषोत्तमः शिवस्थानुर्भूताम्भवो भव न प्रभव प्रभुरीश्वरः स्वयं भूष्यम्भुरादित्य पुष्कराक्षोमः स्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषि पद्मनाभो म श्व कर्मा मनुस्पष्टरो ध्रुवः अग्राह्य शाश्वतकृष्टो लोहिताक्ष प्रदर्दनः प्रभूतस्त्रिक कुब्धाम पवित्रम् मङ्गलम् परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रम अनुत्तमो दुराधर्ष कृतज्ञकृतिरा सुरेशः शरणं शर्म विश्वरेत प्रजा भवः अधः संवत्सरो व्यालप्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपि रमेयात्मा सर्वयोगविः वसुर्वसुमनः सत्यः समात्मा संमिदः समः अमोघ पुण्डरी काक्षो वृषाकृतिः रुद्रो बहुशिरा श्रवाः अमृत शाश्वत स्थानुर्वरारोहो महातमाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेद विरव्यङ्गो वेदाङ्गो वेद वित् कविः ज्यक्ष सुराध्यक्षो धर्म ष्ठश्चतुर्भुजः भ्राजिष्णुर्भो भोक्ता सहिष्णुर्जगदादिजः द्विजः अनघो विजयो जेता विश्वयो निः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघुचिरूर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः ुतिः अनिर्देश्य वपुश्रीवात्मा महासो मही भर्ता श्रीनिवासः सतां गतिः अनिरुद्ध सुरानन्दो गोविन्दो गोविदम्पतिः मरिचिर्दमनो सुपर्णो भुजगोत्तमः हिरण्यनाभस्तु तपः ृक्सिंहः सन्धाता सन्धि स्थिरः अजो दुर्मर्षण शास्ता विश्रुदात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्य पराक्रमः निमिषो निमिष सग् वाचस्पतिरुदारधीः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्र पार आवर्तनो निवृत्तात्मा संवृतः संप्रवर्दनः अधः संवत्तको बन्धिरहिरो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्ट शिष्ट कृक्षुषिः सिद्धार्थः सिद्ध सङ्कल्पसिद्धि दसिद्धि साधनः वृषा हि वृषभो विष्णुर्वृषभर्व वृषोधरः वर्धनो वर्धमानश्च विविक्त श्रुतिसागरः सुभुजो दुर्धरो वाग्नि महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपश्युपि विष्टप्रकाशनः ओजस्तेजोद्युति प्रकाशात्मा प्रतापनः वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रां शुभास्कर द्युतिः अमृतां शुद्धवो भानुश

विश्वबाहुर्महीधरः अच्युत प्रतिथ प्राण प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्त प्रतिष्ठितः स्कन्द स्कन्द धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादेवः पुरन्दरः अशोकस्तारणस्तार शूर शौरिर्जनेश्वरः अनुकूलश्च तावत्त पद्मीपद्मनि भेक्षणः पद्मनाभो रविन्दाक्ष पद्मगर्भः शरीरभृद् महर्धिद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः भीमः समयज्ञो हविर्हरिः सर्वलक्षण लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हे दुर्दोदरः महीधरो महाभागो वेगवानमिदाशनः उद्भवः क्षोभणो देवः श्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परधिपरमस्पष्टस्तुष्ट पुष्टः शुभेक्षणः रामो विरामो विरतो मार्गो नेयोनयोनयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुष प्राणप्राणदप्रणव ऋतुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनकार परमेष्ठी परिग्रहः उग्रसंवत्सरोदक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुप्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्डस्थविष्ठो भूर्धर्म यूपो महामखः न नक्षत्रक्षत्रे महा क्षमः क्षामः समीहनः यज्ञैद्यो मेज्ञश्च क्रतुः सत्रम् सदा गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतस् सुमुखस्सूक्ष्मस् सुघोषस् सुखरस् हृदि मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापन स्ववशो व्यापीनैकात्मा नैक कर्म कृति धर्मीक्षरम् अभिज्ञाता सहस्रां शुर्विधाता कृतलक्षणः गभस्ति लेमिः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देव उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृद्भोक्ता कविन्द्रो भूरि दक्षिणः सोमपो मृतपः सोमः सप्तमः विनयो जयः सत्यसन्धो दाशार्घः सत्त्वम्पतिः जीवो विनयिता साक्षी बुन्दो मिद विक्रमः अम्भो निधिरनन्तात्मा महो दधिशयोन्तकः अजो महार्घस्वाभाव्यो जिता मित्र प्रमोदनः आनन्दो नन्दनो नन्दः सत्य त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपुर त्रिदशाध्यक्षो महावराहो गोविन्द सुषेणः दुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेधा स्वाङ्गो कृष्णो दृढ सङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवान् बल आनन्दी वरमाली हलायुधः आदित्यो ज्योतिरादित्यस्य सहिष्णुगति सप्तमः सुधन्दाखण्ड परशु द्रविण प्रदः दिवस्पृक् सर्व्यासो वाचस्पतिरयो निजः तृसामासाम गच्छम निर्वाणम् संयास कृच्छमशन्तो निष्ठा शान्ति परायणम् शुभोङ्गः शान्ति दश्रेष्ठा कुमुद कुवलेशयः गोहितो गोपरि गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप कृत् शिवः श्रीवत्सवक्षा श्रीवास श्रीपतिः श्रीमताम् वरः श्रीर श्रीनिवास श्रीनिधि श्रीविभावरः श्रीधर श्रीकर श्रेयः श्रीमान् लोक त्रयाश्रयः स्वक्षस्वङ्गश्चतानन्दो नदितात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशयः उदीर्णः सर्वतश्चक्षुरनीश्वात स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकदार्शनः अचुष्मारच्चित् कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धः